सर्वेभ्यो नमो नमः। आज मैं लघु सिद्धांत कौमुदी का संपूर्ण हलंत सुनाने जा रहा हूँ। श्री गणेशाय नमः। अथ हलंत पुल्लिंगाः होढः हसढः सह जलिपदान्ते च लिट् लिड् लिहौ लिहा लिड्भ्यां लिटत्सु लिट्सु दादेर्धातोर्घः झलिपदान्ते चोपदेशे दादेर्धातोर्हस्य घः एकाचो बशो भस् झसन्तस्य धोः धात्वयवस्यैकाचो झसन्तस्य बशो भस्य द्वे पदान्ते च धुक् धुक् दुहौ धुआ धुग्भ्यां धुक्षु वाद्रुमुश्रुश्लिहाम् येषां हस्य वाघो झलिपदान्ते च धृक् धृक् धृड् धृड् द्रुहौ ध्रुवा धृग्भ्यां धृक्षु धृटत्सु एवं मुक् मुक् इत्यादि धात्वादेः शः शः स्नुक् स्नुक् स्नुट् स्नुट् एवं स्निक् स्निक् स्निट् स्निड् विश्ववाट् विश्ववाड् विश्ववाहो विश्ववाह विश्ववाहम् इग्यडः सम्प्रसारणं सम्प्रसारणे परतः पूर्वस्यडः सम्प्रसारणं स्यात् इग्यडः सम्प्रसारणं यडः स्थाने प्रयुज्यमानो या एक सा सम्प्रसारण संज्ञा स्यात् वाह ऊठ भस्य वाह सम्प्रसारण मूठ सम्प्रसारणाच्च सम्प्रसारणादचि परे पूर्वरूप में एकादेशः एते त्युट्सुति वृद्धि विश्वौह इत्यादि चतुर्नडुहोरित्याम् अनयोरां स्यात् सर्वनाम स्थाने परे सा वनडुः अस्य नुं स्यात् सौ परे अनड्वान् अम संबुद्धौ हे नड्वन् हे नड्वाहु हे नड्वः अनडुः अनडुहा वसुस्वंसुध्वं स्वनडुहामधः शांत वसुवन्तस्य संसा देशदः स्यात् पदान्ते अनडुद्भ्याम् इत्यादि पदान्ते शान्तेति किं विद्वान् पदान्ते किं स्रस्तं ध्वस्तं सहेः साडः सः साड्रूपः सहे सस्मूर्धन्यादेशः तुरासाड् तुरासाड् तुरासाहु तुरासाह तुरासाढ्याम् इत्यादि दिव औ दिविति प्रातिपदिकस्य उत्स्यात्सौ सुद्यौ सुदिवौ दिव उद्दिवोन्तादेशुकारः स्यात् पदान्ते सुद्युभ्याम् इत्यादि षट्चतुर्भ्यश्च एभ्य आमनुडागमः रसाभ्यां नोडः समानपदे अचोराभ्यां द्वे अचः पराभ्यां रे फकाराभ्यां परसेरो द्वे वस्तः चतुर्डां चतुर्डां रोह सुपि रोरे सर्गः सुपि सत्वं सस्दुत्ते प्राप्ते शरोचि अचि परे सरोनाद्वे स्तः चतुर्षु मोनो धातोः धातुर्मस्नः पदान्ते किमः कः स्याद् विभक्तौ कः कौक इत्यादि शेषं सर्वत् इदमो महा सौ तदादित्वापवादः इदो पुंसि इदम इदो सौ पुंसि अयं त्यदाद्यत्वे अतो गुणे अपदान्तादतो गुणे पर रूप में एकादेशः दश्च इदमो दस्य महास्याद् विभक्तौ इमो इमे तदादेश संबोधन नास्तीत्युत्सर्गकः अनाप्यकः अकारस्येदम् इदो नाभिभक्तौ आपिति प्रत्याहारः अनेन हलिलोपः अकारस्येदम् इदो लोप आपिहरादो नानर्थके लोन्त्यविधिरनभ्यास विकारे आद्यन्तवदेकस्मिन् एकस्मिन् क्रियमाणं कार्यमादा विवान्त इव स्यात् सुपिचेति दीर्घः आभ्यां नेदमदसोरुकोः अककारयोरिदमदसोर्भिस् ऐस्न एभिः अस्मै एभ्यः अस्मात् अस्य अनयोः येषाम् अस्मिन् अनयोः एषु द्वितीयाट्टौ स्वेनः इदमेतदोरनुवादेशे किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं विधातुं पुनरुपादानम् अनुवादेशः यथा अनेन व्याकरणमधीतमेनं छन्दोऽध्यापयति अनयोः पवित्रं कुलमेनयोः प्रभूतं स्वमिति एनम् एनौ एनान् एनेन एनयोः एनयोः राजा न गीसम्बुद्ध्यो न श्लोपो न गौसम्बुद्धौ च गावुत्तरपदे प्रतिषेधो वक्तव्यः ब्रह्मनिष्ठा राजानौ राजानः राज्ञः न लोपः सुस्वरसंज्ञा तुग्विधिस्कृति सुविधौ स्वरविधौ संज्ञाविधौ कृतितुग्विधौ च न लोपो सिद्धो नान्यत्र राजाश इत्यादौ इत्यसिद्धत्वादात् तुमेत् तुमैस्त्वं च न राजभ्यां राजभिः राज्ञि राजनुराजसु यजवा यजमानो यजमानः न संयोगाद् ववन्तात् ववन्त संयोगादनो कार्यसु लोपो न यजवनः यजवना यजवभ्यां ब्रह्मणा ब्रह्मणा इन्हन् पूषार्यमणांशौ येषां शावैवोपधाय दीर्घो सम्बुद्धो सर्वनामस्थाने शौच इन्नादीनामुधाय दीर्घो सम्बुद्धो सर्वनामस्थाने एकादुत्तरपदेढः एकादुत्तरपदं यस्य तस्मिन् समासे पूर्वपदस्थान्निमित्तात् परस्य प्रातिपदिकान्तरं विभक्तिस्थस्य न सृढः वृत्रहणौ हो हन्तेर्निन्देषु इति प्रत्यये नकारे च परे हन्तेर् हकारस्य कुत्वं वृत्रघ्न इत्यादि एवं सार्गिन् यशस्विन् अर्यमन् पूषन् मघवा बहुलं मघवन् शब्दस्य वात्री इत्यन्तादेशः रि इत् उगिदचां सर्वनामस्थाने धातोः अधातोरुगितो न लोपिनोञ्च तेषनुं स्यात् सर्वनामस्थाने परे मघवान् मघवन्तो मघवन्तः मघोना मघवभ्यां तृत्वभावे मघवसुटी राजवत्
स्वायुव मघो नाम तद्धिते अन्नन्तानां भानामेषां तद्धिते सम्प्रसारणम् मघोना मघुभ्याम एवं श्वन युवन न संप्रसारणे संप्रसारणं संप्रसारणे प्रथः पूर्व संप्रसारणं स्यात् इति कारस्य नेतम् अतएव ज्ञापकादन्त्यस्य पूर्वं संप्रसारणं यूनः यूनः युवभ्याम इत्यादि अर्वा हे अर्वन् अर्वस्त्रसा वनया नया रहितस्यार्वन् इत्यस्याङ्गस्त्री इत्यन्तादेशो न तुसौ अर्वं तौ अर्वन्तः अर्वद्भ्याम इत्यादि पथिमत्रिभुक्षामात् येषामाकारोऽन्तादेशः स्यात् सौ परे अथोऽन्था थोन्था पथिमथो तस्यन्था देशनाम स्थाने परे पथा पंथा पंथानो पंथानः भस्य टेर्लोपः भस्य पथ्यादेश टेर्लोपः पथा पथा पतिभ्याम एवं मथि निर्भुक्षिन् श्रान्ता षट् श्रान्तानान्ता च संख्या षट् संख्या स्यात् च पंचन शब्दो नित्यं बहुवचनान्तः पंच पंच पंचभिः पंचभ्यः पंचभ्यः नोपधाय अनन्तस्योपधाय दीर्घो नामी पंचानां पंचसु अष्टन आविभक्तौ हलादौ वा स्यात् अष्टाभ्य औष् कृताकारादष्टनो जसोरौ अष्टभ्य इति वक्तव्ये कृतात् निर्देशो जसोर विषय आत्मं ज्ञाप्यति अष्टौ अष्टौ अष्टाभ्य अष्टानाम् अष्टासु आत्मभावे अष्टपञ्चवत् ऋत्तिक् दध्रिक् स्रग् दिगुषडिगञ्च युजुकृञ्चाञ्च एभ्यः क्विन् अञ्चेः सुप्युपदे युजिकृञ्चोः केवल्योः कृञ्चे न लोपाभावश्च निपात्यते कनावितौ कृततिङ् अत्र धातुधिकारे तिङ् भिन्नः प्रत्ययः कृतसंज्ञः स्यात् वेरपृक्तस्य अपृक्तस्य वस्य लोपः क्विन् प्रत्ययस्य कुः क्विन् प्रत्ययो यस्मात् तस्य कवर्गोऽन्तादेशः पदान्ते अस्य सिद्धत्वाच्योः कृतकुत्वं ऋत्विक् ऋत्विग् ऋत्विजो ऋत्विग्भ्यां युजेर समासे युजे सर्वनामस्थाने नुं स्याद् समासे सुलोपः संयोगान्तलोपः कुत्वेन न सगः युङ् अनुस्वार परसवर्णौ युञ्जो युञ्जः युग्भ्यां चोहुकु च वर्गस्य कवर्गः स्याज्झलिपदान्ते च सुयुक् सुयुक् सुयुजो सुयुग्भ्यां खन् खञ्जो खन्भ्यां व्रश्ज भ्रश्ज सृज मृज यज राज भ्राजच्छशांशः झलिपदान्ते च जस्तचर्त्वे राट् राट् राजौ राजः राड्भ्या एवं विभ्राट् देवे विश्वसृट् परौ व्रजेः सह पदान्ते परावपदे व्रजेः कुप् स्यात् दीर्घश्च पदान्ते स्वत्वमपि परिव्राट् परिव्राजौ विश्वस्य वसुराटो विश्वशब्दस्य दीर्घोऽन्तादेशः स्यात् वसौ राट् शब्दे च परे विश्वाराट् विश्वाराट् विश्वराजो विश्वराड्भ्यां स्को संयोगाद्योरन्ते च पदान्ते झलि च यः संयोगस्तदाद्यो स्कोर्लोपः भृट्सश्चित्वेन सह झलां च झसि इति सस्वजा भृज्यो भृड्भ्यां तदा दत्तं पररूपत्वं च तदोः सहसावरन्त्ययोः तकादकारयोरनन्त्योः सह स्यात्सौ सहत्यौते सह तौते यः यौये एषः एतौ एते गे प्रथमयोरं युष्मदस्मद्भ्यां परस्य गे इत्येतस्य प्रथमा द्वितीययोश्चामादेशः त्वाहौसौ अन्योर्मपर्यन्तस्त्वाहौ आदेशौ स्तः शेषे लोपः एतयोष्टिलोपः त्वम् अहं युवावौ द्विवचने द्वयोरुक्तावन्योर्मपर्यन्तस्य युवावौस्तो विभक्तौ युवावौस्तो विभक्तौ प्रथमायाश द्विवचने भाषायाम् औङ्गे तयोरात्मं लोके युवाम् आवां यूयवयोजसि अन्योर्मपर्यन्तस्य यूयं वयं त्वमावेकवचने एकस्य उक्तावन्योर्मपर्यन्तस्त्वमौ स्तो विभक्तौ द्वितीयायाञ्च अन्योरात् स्यात् त्वां मां शशो न आभ्यां शशो नः स्यात् अमोपवादः आदेः परस्य संयोगान्तलोपः युष्मान् अस्मान् योति अन्योरेकारादेशः स्यादनादेशः यादौ परतः त्वया मया युष्मदस्मदोरनादेशे अनुरास्यादनादेशः हलादौ विभक्तौ युवाभ्याम् आवाभ्यां युष्माभिः अस्माभिः तुभ्यं महीयोगे अन्योर्मपर्यन्तस्य तिलोपः तुभ्यं मह्यं भ्यसोभ्यम् आभ्यां परस्य युष्मभ्यम् अस्मभ्यम् एकवचनस्य च आभ्यां गसैरत् युष्मत् अस्मत् पंचम्या आभ्यां पंचम्या भ्यसो स्यात् युष्मत् अस्मत् तव मम गसि अन्योर्मपर्यन्तस्य तव अन्योर्मपर्यन्तस्य युष्मत् अस्मत् तव मम गसि अन्योर्मपर्यन्तस्य तव मम गसि अन्योर्मपर्यन्तस्य तव ममस्तो गसि युष्मदस्मद्भ्यां गसोस् तव मम युवयोः आवयोः साम आकम् आभ्यां परस्य साम आकं स्यात् युष्माकम् अस्माकं त्वयि मयि युवयोः आवयोः युष्मासु अस्मासु युष्मदस्मदौ षष्ठी चतुर्थी द्वितीयास्थयोर्वां नावौ पदात् पर्योरपादादौ स्थितयोः षष्ठादिविशिष्टयोर्वाम्नौ इत्यादेशौ स्तः बहुवचनस्य वसनसौ उक्तविधयोरनयोः षष्ट्यादिबहुवचनान्तयोर्वसनसौ स्तः ते मया वेकवचनस्य उक्तविधयोरनयोः षष्ठी चतुर्थी एकवचनान्तयोस्ते मे एतौ स्तः त्वामौ द्वितीयायाः द्वितीयैकवचनान्तयोस्त्वामा इत्यादेशौ स्तः
श्रेषस्त्वावतु मापीह दत्तात्ते मे विशर्मसः स्वामी ते मेऽपि सा हरिः पातु वामपि नो विभुः सुखं वां नो ददात्वीशः पतिर्वामपि नो हरिः सोऽव्याद्वो नः शिवं वो नो दद्यात् सेव्योऽत्र वः सनः। एक वाक्ये युष्मदस्मदादेशः वक्तव्या एक तिङ् वाक्यम् ओदनं पतितव भविष्यति एते वा नावादे वा वक्तव्या अन्वादेशित नित्यं सुधाता ते भक्तो सुधाता तव भक्तोऽस्ति वा तस्मै ते नम इत्येव सुपादौ पादः पत्पाच्छब्दाङ्गं मृदङ्गं भं तद्वयवस पाच्छब्दस्पदादेशः सुपदः सुपाभ्याम् अग्निमथौ अग्निमथः अनिदितां हलुब्धायाः किङ् हलन्तानां मनिदितामङ्गानां उथनस्य लोपः किति नुं संयुगान्तस्य लोपः न सुकृत्वेन गः प्राञ्चौ प्राञ्चः अचः लुप्तनकारस्याञ्चतिर्भस्याकारस्य लोपः चौलुप्ताकार नकाराञ्चते परो पूर्वस्याडो दीर्घः प्राचः प्राग्भ्यां प्रत्यङ् प्रत्यञ्च प्रतीचः प्रत्यग्भ्याम् उद एत उच्छब्दात् परश्लुप्तकारस्याञ्चतिर्भस्याकारस्वीत् उदीचः उदग्भ्यां समः समिवः प्रत्ययान्तेञ्चतो सम्यञ्च समीचः सम्यग्भ्यां सहस्य सध्रे तथा सध्र्यं तिरसिस्तिर्यलोपे अलुप्ताकारेञ्चतो वप्रत्ययान्ते तिरसिस्तिर्यादेशः तिर्यञ्च तिरशतिर्यग्भ्यां नाञ्चेः पूजायां पूजार्थस्याञ्चतेरुद्धाय न सुलोपो न प्राञ्चौ न लोपाभावादलोपो न प्राञ्चः प्राङ्भ्यां प्राङ्क्षु एवं पूजार्थे प्रत्यङ्गादयः कृञ्चौ कृङ्भ्यां पयोमुचोपयोमुभ्याम् उगित्वानुमि अत्र शान्तसंयोगस्य महतश्च यो नकारस्योपधयः दीर्घो सम्बुद्धो सर्वनाम स्थाने महान् महान्तो महान्तः हे महान् महाद्भ्याम् अत्र सन्तस्य च धातोः अत्वन्तस्योपधाय दीर्घो धातुभिन्ना सन्तश्च सम्बुद्धो सौपरे उगित्वानुं धीमान् धीमन्तो धीमन्तः हे धीमससादो महद्वद्भातेर्डवतो डित्तसामर्थ्याधवस्यापिटेर्लोपः भवान् भवन्तो भवन्तः सत्रन्तस्य भवान् उभे अभ्यस्तं षाष्ठद्वित्वप्रकरणे ये द्वे विहिते ते उभे समुदिते अभ्यस्तसंज्ञे स्तः नाभ्यस्ताच्छतुः अभ्यस्तात् परो सतुर्नुं न ददद्ददद्ददतौ दत्तः जक्षित्यादयः षड् धातवोऽन्ये जक्षितिश्च सप्तम एते अभ्यस्तसंज्ञाः स्युः जक्षतौ जक्षितः एवं जाग्रद्दरिद्रस्सासच्चकासत् गुपौ गुपः गुभ्यां त्यदादिषु दृशो नालोचने कैश्च त्यदादिषूपदेशु ज्ञानार्थादृशेः कहीं स्याच्चात् क्विन् सर्वनाम्नः सर्वनाम्न आकारोन्तादेशः स्यादृग्दृश्वतुषु तादृक्तादृशौ तादृशभ्यां वृश्चेत साहजस्त चलते विट विषविषाविड्भ्यां नशेर्वा नशे कवर्मोन्तादेशो वा पदान्ते नक् नग् नट् नट् नशो नशो नग्भ्यां नट्भ्यां स्पृशो नुदुके क्विन् अनुदुके सुप्युपदे स्पृशे क्विन् घृतस्पृशो घृतस्पृशः दध्रिग्दध्रिशो दध्रिग्भ्यां रत्नमुषो रत्नमुभ्यां षड्भिः षडां षट्सु ऋत्वं प्रतिशतस्य सिद्धत्वा सजुषो रुतिरुत्वं रो रुग्धाय दीर्घिकः रेफवान्ते धातो रुग्धायको दीर्घ पदान्ते पिपठी पिपठितो पिपठीर्भ्यां नुं विसर्जने सर्ववाये एतैः प्रत्येकं व्यवधाने इडुकुभ्यां परस्य सस्य मूर्धन्यादेशः इष्टुत्वेन पूर्वस्य सः पिपठीषु पिपठीषु चिकीर्भ्यां चिकीर्षु विद्वान् विद्वांसो हे विद्वान् वसोः सम्प्रसारणं वस्वन्तस्य भस्य सम्प्रसारणं स्यात् वसुसंस्कृतिदः विद्वद्भ्यां पुंसो सुं सर्वनामस्थाने विवक्षिते पुंसो सुं स्यात् पुमान् हे पुमन् पुमांसो पुंसः पुंभ्यां पुष्णु पुंभ्यां पुंसु ऋदुसनेत्यनं उसना उसनसौ अस्य सम्बुद्धो वानं लोपश्च वा वाच्यः हे उसन् हे उसनन् हे उसना हे उसनसौ उसनोभ्यां उसनसु अनेहा अनेहसौ हे अनेहा वेधाः वेधसो हे वेधा वेधोभ्याम् अदस् औ सुलोपश्च अदस् औकारान्तादेशः स्यात् सौ परे सुलोपश्च तदोरिति सह तदादित्वं पररूपत्वं वृद्धि अदसो सेर्धातु दोमा अदसो शान्तस् धातुपरस्त उदूतो स्तोदस्य मश्च आन्तरतम्याधर्षस् उ दीर्घस् उ अमूतसि गुणः
एतीत् बहुवचने अधसो धातुप्रत्ययस्य ईदस्य मो भववर्थोक्तो अमी पूर्वत्र सिद्धमिति प्राक् पश्चादुत्तमत्वे अमु अमु अमुत्वे कृते घी संज्ञायां न भावः न मु ने न भावे कर्तव्य कृते च मु भावो न सिद्धः अमुना अमुभ्याम् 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 अम्बिभिः अमुष्मे अमीभ्याम् अमुष्मात् अमुस् अमयो अमयो अमीषाम् अमुस्मिन् अमीषु इति हलन्त पुल्लिङ्गाः। अथ हलन्त स्त्रीलिङ्गाः नहोधाः नहोहसधः स्याज्जलिपदान्ते च न हि वृत्ति वृषि व्यधि रुचि सहित निशिक्वौ कुर्वन्तेषु पूर्वपदस्य दीर्घः उपानत् उपानद् उपानौ उपानत्सु क्विन्नन्तत्वात् कुत्वेन घा उष्णिक् उष्णिक् उष्ण्यो उष्णिक्भ्यां द्यौः दिवो दिवः द्युभ्यां गीः गिरो गिरः एवं पूः चतस्रः चतस्रीणां काकेकाः सर्वावत् यः इदमोदस्य इयं तदादित्वं पररूपत्वं टाप् दश्येति इमे इमा इमाम अन्या हलिलोपा आभ्याम आभि अस्सी अस्यानियो आसाम तदादित्वं टाप् स्यात्तेता एवं तद एतद् वाक् वाग् वाचौ वाचा वाग्भ्याम वाक्षु अपशब्दो नित्यं बहुवचनान्तः आपः अपः अपो भी अपस्तकारो भादौ प्रत्यये अपस्तकारो भादौ प्रत्यये अद्भि अद्भ्य अद्भ्यापाम अपसु कुन अद्भ्यद्भ्यद्भ्यापाम अपसु दिक् दिक् दिशो दिशा दिग्भ्यां त्यदा दिश्विति दिशे कुन विधानाद्नित्रात्वं दृक् दृक् दिशो दृग्भ्यां त्विट् त्विट् दिशो त्विट्भ्यां सस् दिशो रुरित्वं सजु सजुषो सजूर्भ्याम् आशीः आशिषौ आशीर्भ्याम् असौ आशीः आशिषौ आशीर्भ्याम् असौ उत्तमत्वे अमु अमु अमुया अमुभ्याम् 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 अमुभिः अमुष्ये अमुभ्या अमुभ्या अमुष्या अमुयोः अमुयोः अमुषाम् अमुष्याम् अमुषु इति हलन्त स्त्रीलिङ्गाः। अथ हलन्त नपुंसकलिङ्गाः समो लुक् स्वनडुत् स्वनडुः स्वनडुहि चतुरन्दुरित्यां स्वनड्वाय पुनस्तद्वत् शेषं पुंवत् एवं धनु चतुरन्दुहोरित्वां स्वनड्वाहि पुनस्तद्वत् शेषं पुंवत् वाह वारी वारी वार्भ्यां चत्वारि किं के कानि इदम् इमे इमानि अनुवादेन नपुंसके वा एनद् वक्तव्यः एनत् एते एतानि एनेन एनयोः अहा विभाषा ग्रीष्योः अहनि अहनि अहानि अहन अहन नित्यसुरुः पदान्ते अहोभ्यां दण्डि दण्डिनी दण्डिनी दण्डिना दण्डिभ्यां सुपति टेर् लोभा सुपथिः सुपन्तानि ऊर्ग ऊर्ग ऊर्जि ऊर्जि नरजानां संयोगः तत्तेतानि यति येयानि एतत् एतेतानि गवाग् गवाग् गोची गवाञ्चि पुनस्तद्वत् गोचा गवाग्भ्यां सकृत् सकृति सकृन्ति ददत् वा नपुंसकस्य अभ्यस्तात्परो यः शता तदन्तस्य क्लीबस्य वानुं सर्वनामस्थाने ददन्ति ददति तुदत् आच्छीनद्योर्नुम् अवर्णान्ता दङ्गात्परो यः चतुरवयवस्तदन्तस्य नुम्वा शीनद्यो तुदन्ति तुदति तुदन्ति शप्स्यनोर्नित्यं शप्स्यनोरात्परो यः चतुरवयवस्तदन्तस्य नित्यं नुं शीनद्योः पचन्ति पचन्ति दिव्यत् दिव्यन्ति दिव्यन्ति धनुः धनुषि शान्तेति दीर्घा नुं विसर्जनीये स धनुषि धनुषा धनुर्भ्यामेव चक्षुरविराधयः पयः पयसि पयांसि पयसा पयोभ्याम् अधः विभक्तिकार्यम् उत्तमत्वे अमु अमून् शेषं पुंवत् इति हलन्त नपुंसकलिङ्गाः इति षड्लिङ्ग प्रकरणम्। यदि आज के कंठस्थ पाठ में कोई भी त्रुटि हो तो कृपया करके कमेंट बॉक्स में कमेंट करें। सर्वेभ्यो नमो नमः। राधे राधे।